नित्यानन्दसहोदितं श्रीनन्दनन्दनं वन्दे राधिका चरणद्वयं गोपीजनसमायुक्तं वृन्दावनमनोहरम् गुरवे गौरचन्द्राय राधिकाय तदालये कृष्णाय कृष्णभगताय तद्भगताय नमो नमः। वाञ्छाकल्पतरुर्भ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। पतितपावन परम करुणामय परम आराध्यतम गुरुपाद पद्म नित्यलीला प्रविष्ट विष्णुपाद परमहंस शिल भक्ति वल्लभ तीर्थ गोस्वामी गुरु महाराज जी के श्री अभय चरण कमल में अनंत कोटि साष्टांग दंडवत प्रणाम करते हुए उनकी यही तो की कृपा प्रार्थना करता हूँ। परमाराध्यतम शिक्षा गुरुपाद पद्म नित्यलीला प्रविष्टम विष्णुपाद परमहंस शिल भक्ति विज्ञान भारती गोस्वामी महाराज जी के चरण कमल में अनंत कोटि साष्टांग दंडवत प्रणाम करते हुए उनकी यही तो की कृपा प्रार्थना करता हूँ। आज गीता जयंती महामहोत्सव है और साथ में मोक्षदा एकादशी तिथि भरा भी है। हम लोग प्रातःकालीन पारायण में श्रीमद् भगवद गीता के प्रथम अध्याय से लेकर नवम अध्याय तक पारायण किया था। अभी नवम अध्याय से लेकर अष्टादश अध्याय तक हम लोग पारायण करेंगे। वैसे भगवान अनंत है तो उनका सब कुछ अनंत है। फिर भगवान के मुखारबिंद से निकली हुई इस श्रीमद् भगवद गीता के भावों का चिंतन का क्या कभी अंत आ सकता है? भले ही कोई व्यक्ति मरुभूमि के बालू का कणिका को गिनने में समर्थ होए, भले ही, परंतु श्रीमद् भगवद गीता के भावों का जो कि स्वयं भगवान पद्मनाभ के मुखारबिंद से निकली हुई है, उनके उस भावों का कभी कोई अंत नहीं प्राप्त कर सकता है। हमने देखा है कि श्रीमद् भगवद गीता के ऊपर बहुत से आचार्यों ने अलग अलग टीकाएं रचना की है। तो उनके टीका के अनुसार यदि हम लोग चलें तो अवश्य उसमें हमारा कल्याण होगा, परंतु वे टीका से ही केवल भगवत निःसृत वाणी का, गीतोपनिषद का, गीता के अर्थ का हम पूरा ज्ञान प्राप्त कर लेंगे, वो संभव नहीं है। इसलिए आज तक श्रीमद् भगवद गीता के ऊपर जितनी भी टीकाएं लिखी गई है, यदि वे सभी टीकाओं को, उन सभी टीकाओं के अर्थ को हम लोग एकत्रित कर लें तो भी क्या गीता के अर्थ पूरा हो सकता है? नहीं हो सकता है। जैसे किसी कुएं से सैकड़ों लोग उस कुएं के पानी खींच खींच करके उसका पानी पीते हैं, अपने व्यवहार में लाते हैं, लेकिन वे कुआं जैसे कि वैसे ही भरा रहता है, कम नहीं होता।
लेकिन कहते हैं भले ही कभी भी कुएं का जल समाप्त हो सके, ऐसे ही जितने भी असंख्य टीकाएं आज तक श्रीमद् भगवद गीता के ऊपर लिखी गई है, बोलते हैं वे सब टीकाएं भले ही अलग अलग अनंत प्रकार से हो सकता है, अलग अलग रूप से हो सकता है, अलग अलग भावों के चिंतन से हो सकता है, क्या अनंत टीकाओं का रचना करने के बावजूद भी क्या भगवद गीता के श्लोक का कुछ कमी होता है, कुछ खंडित होता है? वैसे के वैसी ही रहती है। श्रीमद् भागवत गीता के भावों का कभी अंत नहीं होता, चाहे आप असंख्य टीकाएं क्यों ना रचना कर दो। कुएं के जल की सीमा कभी समाप्त हो सकती है, परंतु भगवत गीता के भावों का सीमा कभी भी समाप्त नहीं हो सकता है। इसीलिए कहते हैं ना, ये श्रीमद् भगवत गीता ये ऐसा एक विलक्षण ग्रंथ है जिसका आज तक ना कोई उसको पार पा सका है, ना कोई पार पाता है, और ना कभी भविष्यत में वे उसको पार पा पाएगा, नहीं पा सकता है। श्रीमद् भगवद गीता के इन श्लोकों के अंदर गहरा उतर करके यदि कोई अध्ययन करे, मनन करे, चिंतन करे, तो प्रत्येक क्षण उसको नए नए विलक्षण भाव उसके हृदय में जागृत होता है, नए नए भाव। इसलिए भगवत गीता में जितना भाव भरा है उतना भाव किसी के बुद्धि में नहीं आ सकता। जितना बुद्धि में आता है उतना मन में नहीं आ सकता, और जितना मन में आता है उतना कहने में नहीं आता, और जितना कहने में आता है उतना उस टीका के माध्यम से लिखने में नहीं आता है। इसलिए संत कृपा से, भगवत कृपा से केवल श्रीमद् भागवत गीता के भावों को समझा जाता है, न च टीकया, न च बुद्धिया, ना तो बुद्धि के द्वारा ना तो टीका के द्वारा कोई भी इसको समझ नहीं सकता है। इसलिए आइए भगवान के मुख निसृत उन गीतोपनिषद का अभी हम लोग 10वां अध्याय से 8वां अध्याय तक पारायण करेंगे, क्योंकि सुबह हम लोग प्रथम से 9वां अध्याय तक पारायण कर लिया था। गीता सुगीता कर्तव्या किमन्ये शास्त्र विस्तरे या स्वयं पद्मनाभस्य मुख पद्माद् विनिसृताः। अथ 10वां अध्याय। श्री भगवान उवाच। ले लीजिए भगवद गीता, दे दो उनको। हाँ साथ में पढ़िए। हाँ हाँ कुर्सी में बैठो ना। भूय एव महाबाहो शृणु मे परमं वचः यत्ते अहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणाः प्रभवं न महर्षयः अहम् आदिर्हि देवानां महर्षीणां च सर्वशः यो माम् अजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्तेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः समः
सुखम दुखम भवो भावो भयम चा भयमेव च अहिंसा समता तुष्टि स्तपोदानम यशो अयशः भवन्ति भावभूतानां मत्त एव पृथग्विधा महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मनसा जाता येषां लोक इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सो अविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजते मां बुधा भाव समन्विताः मत्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ते च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयामि आत्मभावस्तु ज्ञानदीपेन भास्वताम् अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं नैव ब्रवीषि मे सर्वम् एतद्धृतं मन्ये यत् मां वदसि केशव न हि ते भगवद्व्यक्तिं विदुर्देवानदानवः स्वयम् एव आत्मनात्मानं वेत्थत्वं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते वक्तुम् अर्हसि अशेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिर्लोकान् इमां त्वं प्राप्य तिष्ठति कथं विद्यामहं योगीं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवत्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मेऽमृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहम् आत्मा गुडाकेश सर्वभूताशयस्थितः अहम् आदिश्च मध्यमश्च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषां रवि अंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतनां रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावको चास्मि मेरुः शिखरिणामहं पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगुरहं गिरामस्मैकमक्षरं यज्ञानां जपयज्ञो अस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः श्रवसमस्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनाम् अस्मि कामधृक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यदसामहं पितॄणाम् अर्यमा चास्मि यमः संयमतामहं प्रह्लाद चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगीन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभूतामहं
झषाणां मकरश्चास्मि श्रुतसामस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च मध्यं चैवाहमर्जुन आध्यात्मविद्याविद्यानां वादः प्रपदतामहम् अक्षराणाम् ओंकारोमस्मि द्वन्द्वः सामासिकस्य च अहम् एवाक्षयः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीवाक्चनारीणां स्मृतिर्मेधा धृतिक्षमां बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षो अहं ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं जयो अस्मि व्यवसायो अस्मि सत्वं सत्त्ववतामहं वृष्णीनां वासुदेवो अस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीति अस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यत् चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरं नान्तो अस्ति मम दिव्यानां विभूतीनां परं तपम् एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया यद् यद् विभूतिमत्सत्त्वं श्रीमद्ऊर्जितम् एव वां तत्तद् एवागच्छत्वं मम तेजो संभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टव्याहमिदं कृष्णम् एकांशेन स्थितो जगत्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम 10मोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ एकादशोऽध्यायः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यम् आध्यात्मसंगितं यत्स्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्म्यम् अपि चाव्ययम् एवम् एतद्यथार्थं त्वम् आत्मानं परमेश्वरं द्रष्टुम् इच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमं मन्यसे यद् यत् शक्यं मया द्रष्टुमिति प्रभु योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशो अथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च पश्यान्दित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहुन्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्चाद्यः सचराचरं मम देहे गुडाकेशं यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनन्यैव स्वचक्षुषां दिव्यं ददामि ते चक्षुः पश्य मे युगमैश्वरम्। संजय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयम् आशपर्याय पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेक अद्भुतदर्शनम् अनेक दिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थितां यदि वः सादृशी सा स्याद् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं
प्रविभक्तम् अनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमाधनं जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माण्डमेशं कमलासनस्थं ऋषिंश्च सर्वानुरगांश्च दिव्याम् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपं किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्ताद् दीप्तानलार्कद्युतिमप्रमेयं तमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानं तमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यं मनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं ध्यावात् पृथिव्यारिदुरत्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति त्यक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवये च साध्या विश्वे अश्विनौ मरुतचुष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घां वीक्ष्यन्ति त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरूपादं बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकः प्रव्यथितास्तथाहं नभः स्पृशं दीप्तमनेकवर्णं व्यत्ताननं दीप्तं विशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि समं च विष्णुं दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मं प्रसीद देवेश जगत्निवासम् अमी च त्वां धृतराष्ट्रस्य पुत्रः सर्वे सहेवावनिपालसङ्घे भीष्मो द्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुखे वक्त्राणि ते त्वरमणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यते चूर्णितेरुत्तमाङ्गे यथा नदीनां बहवो अम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्राण्यभिज्वलन्ति यथा प्रदीप्तं ज्वलन्तं प्रसङ्गात् पतङ्गात् विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका स्तवापि वक्त्राणि समृद्धवेगाः लेलीह्य शीघ्रसमानः समन्ताद् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रः प्रतपन्ति विष्णुम् आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनिकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समुद्रं मयैवेते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्
द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतास्त्वं जहिमां व्यतिष्ठा युद्धस्वजेतासि रणे सपत्नात्। संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने हृषिकेश तव प्रकृत्या जगत्प्रहुष्यत्यनुरज्यते च रक्ष्यांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गां कस्माद् च तेन नमिरन् महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास तमक्षरं सत्परं यद् तमादिदेवः पुरुषः पुराणं स्तमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपं वायुर्जमो अग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च। दरवाजा बंद करना। नमो नमस्तेषु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वम् अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वम् सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसकृतोऽसि विहारशय्यासनभोजनेषु एको अथवाप्याच्युत तत्समक्ष्यं तक्ष्यामये त्वामहं प्रमेयं पितासि लोकस्य चराचरस्य तमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समो अस्त्यभ्यधिककुतोऽन्यो लोकत्रये अप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीढ्यम् पितेव पुत्रस्य सखेव सख्यो प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासं किरीटिनं गदिनं चक्रहस्तं इच्छामि त्वां द्रष्टुमहं तथैव तनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यत्मै त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाध्ययनैः न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यहं नृलोके द्रष्टुं तदन्येन कुरु प्रवीरम् मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृङ्ममेदम् व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आस्पासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्य जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं
दृष्टवानसि यत् मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणां नाहं व्यजैर्न तपसा न दानेन न चैर्ययां शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वन्नया शक्यम् अहम् एवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रविष्टुं च परं तपम् मत्कर्म कृत् मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डवम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप दर्शन योगो नाम एकादशो अध्यायः। अथ द्वादश अध्याय। अर्जुन उवाच एवं सतत युक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्री भगवानुवाच मया वेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता स्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुटस्थम् अचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशो अधिकस्तरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्तां मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मया वेशितचेतसां मयैव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मयैव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातुं धनञ्जयम् अभ्यासे अप्यस्मर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतद् अप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासाद् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्ति निरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहंकारः समदुःखः सुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनो बुद्धिर्यो मद्भक्तः समप्रियः यस्मान्न उद्विजते लोको लोकान्न उद्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्ष्य शुचिर्दक्ष उदासीनो गतव्यथः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानपमानयोः शीतोष्ण सुख दुःखेषु समः संगविवर्जितः तुल्य निंदा स्तुतिर्मौनी संतुष्टो येन केनचिद् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते श्रद्धानमत्परमा भक्तास्ते अतीव मे प्रियाः। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे
श्री कृष्णार्जुन संवादे भक्ति योगो नाम 12वाध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ 13वाध्यायः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतद्यो वेत्ति तं प्राहो क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तद्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक्त्वं यद्विकार्यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहंकारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पंचम चेन्द्रियगोचरः। इच्छा द्वेष सुखम दुःखम संघातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मविनिग्रहम् इन्द्रियार्थेषु वैराग्य मनहंकार एव च जन्म मृत्युजराव्याधि दुःख दोषानुदर्शनम् आसक्ति अनभिष्वङ्गः पुत्रदार गृहादिषु नित्यं च समचित्तत्वं मिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वं मरतिर्जनसंसदि आध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतद् ज्ञानमिति प्रोक्तम् अज्ञानं यदतो अन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यद्ज्ञात्वम् अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासच्च उच्यते सर्वतः पाणिपादं तद् सर्वतो अक्षिशिरोमुखं सर्वतः श्रुतिमतलोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितं असक्तं सर्वभूतचैव निर्गुणं गुणभक्तृ च बहिरन्तस्य भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदभिज्ञेयं दूरस्थं चान्तिके च तद् अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभर्तृ च तद्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तद्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायुपपद्यते प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांशगुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गो अस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहे अस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयो अभिजायते ध्यानेन आत्मनि पश्यन्ति केचित् आत्मानमात्मनाम् अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वा अन्येभ्य उपासते
ते अपि चातितरन्त्येव मृत्युं श्रुते परायणाः। यावत् संजायते किंचित् सत्वं स्थावरजंगमं क्षेत्रक्षेत्रज्ञयो संयोगात् तद्विद्धि भरतर्षभं। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् स विनश्यन्तं यः पश्यन्ति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिनस्त्वम् आत्मन आत्मानं ततो याति परां गतिं। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। यदा भूतपृथग्भावम् एकस्थम् अनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वा निर्गुणत्वात् परमात्मायमव्ययम् अव्ययः शरीरस्थो अपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सूक्ष्म्याद् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मा नोपलिप्यते। यथा प्रकाशयत्येकः कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवम् अंतरं ज्ञानचक्षुषां भूतप्रकृतिमोक्षं च ये विदुर्जान्ति ते परम्। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योग नाम त्रयोदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यद् ज्ञात्वा मुनयः सर्वे परां सांसिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यम् आगतः सर्गे अपि नोपजायन्ते प्रलये च व्यथन्ति च। मम योनि महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्म महद्योनि अहं बीजप्रदः पिता। सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्वं निर्मलत्वात् प्रकाशकम् अनामयम् गुणसंगेन बध्नाते ज्ञानसंगेन चानघ। रजोरागत्मिक विद्धि तृष्णासंगसमुद्भवम् तत् निबध्नाति कौन्तेय कर्मसंगेन देहिनां। तमस्तद् अज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिस्तत् निबध्नाति भारतं। सत्वं सुखे संजयति रजः कर्मणि भारतं। ज्ञानम् आवृत्य तु तमः प्रमादे संजयत्युतं। रजस्तमश्चाभिभूय सत्वं भवति भारतं। रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्याद् विवृद्धं सत्वमित्युतं। लोभः प्रवृत्तिरारम्भः कर्मणाम् असमः स्पृहाम्। रजस्यतानि जायन्ते विवृद्धे भरतर्षभम्। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च। तमस्यतानि जायन्ते विवृद्धे कुरु नन्दनं। यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत्। तदुत्तमविदां लोकान् अमलान् प्रतिपद्यते। रजसे प्रलयं गत्वा कर्मसंगेषु जायते। तथा प्रलीनस्तमसे
मूढ़योनिषु जायते कर्मणः सुकृतस्याहो सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम अज्ञानं तमसः फलं सत्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादा मोह तमसो भवतो अज्ञानम एव च ऊर्ध्वं गच्छन्ति सत्त्वस्थां मध्ये तिष्ठन्ति राजसः जघन्य गुणवृत्तिस्थां अधो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सुअधिगच्छति गुणान् एतान् अतीत्य त्रीन् देहि देहसमुद्भवान् जन्मं मृत्युजरा दुःखैर् विमुक्तो अमृतमश्नुते अर्जुन उवाच कैलिङ्गैस्त्रिगुणान् एतान् अतीतो भवति प्रभो किमाचारः कथं चेतां स्त्रीगुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न दृष्टि संप्रवृत्तानि न निवृत्तानि काङ्क्षते उदासीन बदासीनो गुणेभ्यः न विचाल्यते गुणा वर्तन्त इत्येवं यो अवतिष्ठति नेङ्गते समदुःखसुखस्वस्थं समलोष्ट्रास्मकाञ्चनः तुल्यप्रिया प्रियो धीरं स्तुल्यनिन्दात्मसंस्तुतिं मानापमानयोः स्तुल्यमित्र अरिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्येतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अस्वस्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्त्यं वेद स वेदवेद अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलान्यनुसन्तितानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न सम्प्रतिष्ठा अस्पत्थमेनं सुविरूढमूलं मसङ्गशास्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयम् तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता पुराणे निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्तः सुखदुःखसंज्ञैर्गच्छन्ति मूढाः पदमव्ययं तद् न तद्भासयते सूर्यो न शशांको न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूत सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वर गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुश्वसनं च रसनं घ्राणमेव च
अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ते पश्यन्ते ज्ञानचक्षुषो यतन्तो यज्ञश्चैनं पश्यन्ति आत्मन्यथावस्थितं यतन्तो अप्यकृतात्मानो नैनं पश्यन्ति चेतसः यद् आदित्यगतं तेजो जगद्भासयते अखिलं यद् चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयामि अहम् ओजसा पुष्णामि चौषधिः सर्वः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमो पुरुषो लोके क्षरचाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थो अक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति उदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मादक्षरमतीतोऽहम् अक्षरादपि च उत्तमः अतो अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो माम् एवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत एते गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत। ओम तत्सदिते श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ षोडशोऽध्यायः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगविवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोध त्यागः शान्तिरपैशुनं दया भूतस्वलोलुत्वं मार्दवं हीरचापलं तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदि चैवम् अभिजातस्य भारतं दम्भो दर्पो अभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं देवी सम्पद विमुक्षाय निबध्नायासुरीमतां मा शुचः सम्पदं देवीम् अभिजातोऽसि पाण्डवं दो भूतसर्गलोके अस्मिन् दैव आसुर एव च दैवो विस्तरसः प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगद् आहुरमीश्वरम् अपरस्परसम्भूतं किमन्यत् कारकं हेतुकम् एतां दृष्टिम् अवष्टभ्य नष्टात्मानो अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः क्षयाय जगतो अहितः कामम् आश्रित्य दुष्पुरं दम्भमानमदान्विताः मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते अशुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावद् इति निश्चिताः आशापाशशतैर्बद्धा कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदम् अद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्
इदमस्तिदम अपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिष्ये च परानपि ईश्वरो अहम् अम्भोगी सिद्धो अहं बलवान् सुखी आढ्यो अभिवान् जानस्मि यो अन्यो अस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्यज्ञान विमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ते नरके अशुचौ आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेन अभितिपूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संस्थितः मामात्मा परदेहेषु प्रद्विषन्तो अभ्यसूयकः तानहं द्विषतः क्रीडान् संसारेषु नराधमान् क्षिपाम्य अजस्रमशुभान् आसुरिश्चैव योनिषु आसुरीं योनिम् आपन्ना मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यास्त्यदमागतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मात् एतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयस्ततो याते परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रप्रमाणं ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सदिते श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे देवासुर संपद विभाग योगो नाम षोडशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ सप्तदशोऽध्याय। अर्जुन उवाच ये शास्त्र विधिमुत्सृज्य वर्तन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजां सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारतं श्रद्धामयो अयं पुरुषो यो यच्छ्रद्धः स एव सां यजन्ते सात्विका देवान् यक्षरक्ष्यांसि राजसः पीतान् भूतगणांश्चैव चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भा अहंकार संयुक्ता कामरागबलान्वितां कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यानुसुरानिश्चयान्। आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिदं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्यः स्निग्धा स्थिरा हृदया आहारः सात्विक प्रियाः। दरवाजा बंद करना। कटुअम्लवणाति उष्ण तीक्ष्ण रुक्षविदाहिनाः आहारः राजसश्रेष्ठा दुःख शोकमयप्रदाः यातयामं गतरसं पोतिपर्युषितं च यद् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो युज्यते यष्टव्यम् एवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यद् युज्यते भरतश्रेष्ठ तं यज्ञं विधिराजसं विधिहीनमसृष्टानं मन्त्रहीनं च दक्षिणं
श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यद् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनः प्रसादः सौम्यत्वं मौनम् आत्मविनिग्रहं भावसंशुद्धिरित्येतद् तपमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्ष्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यद् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं। मूढग्राहेण आत्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं। दातव्यम् इति यद् दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्युप्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। आदेशकाले यद् दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सत् इति निर्देशो ब्रह्माणं त्रिविधः स्मृतः। ब्राह्मणंस्तेन वेदाश्च यज्ञाश्च विहिता पुरां। तस्मात् ॐ इति उदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां। तदित्यन्नम् अभिसन्धाय फलं यज्ञतपः क्रिया दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। प्रशस्ते कर्मणि तथा सत्शब्दः पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदिति योच्यते। कर्म चैव तदर्थीयं सदित्येव अभिधीयते। अश्रद्धया हुतं दत्तं तपस्तत्तं कृतं च यद् असदिति उच्यते पार्थ न चत्प्रीत्यनोइह। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ अष्टदशोऽध्यायः। अर्जुनोवाच सन्न्यास्यस्य महाबाहो तत्त्वम् इच्छामि वेदितुं तागस्य च हृषिकेश पृथक् केशिनिषूदनं। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुर्त्यागं विचक्षणाः। त्याज्यं दोषवदिक्येकं कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमं। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकृतितः। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानि इति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते। महादत्तस्य परित्याग तामसः परिकीर्तितः। दुःखम् इत्येव यत्कर्म कायक्लेशभयात् त्यजेत्। सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यम् इत्येव यत्कर्म नियतं क्रियते अर्जुनं। संगं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते।
त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागे सत्यागे इति अभिधीयते। अनिष्टम इष्टम मिश्रम च त्रिविधम कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित् पंचैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धे सर्वकर्मणाम् अधिष्ठानं च कर्ता करणं च पृथक् विधां तद्विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमं शरीर वाङ् मनोभिर्यद् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पंचते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत् कृतबुद्धित्वात् न स पश्यति दुर्मति यस्य नाहं कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स हिमां लोकान् न हन्ते न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रह ज्ञानं कर्मं च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भाव्यम् अव्ययम् इक्ष्यते अविभक्तं विभक्तेषु तद्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यद्ज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तद्ज्ञानं विद्धि राजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तं हेतुकम् अतत्त्वार्थमदल्पं च तत्तामसमुदाहृतं नियतं संगरहितं रागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनभिक्ष्य च पौरुषं मोहाद् आरभ्यते कर्म यत्तामसमुच्यते मुक्तसंगो अनहंवादी धृति उत्साहसमन्वितः सिद्ध्य सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेप्सु लुब्धो हिंसात्मको शुचि हर्ष शोकान्वितः कर्ता राजसः परिकीर्तिता अयुक्तः प्राकृतः स्तब्धः सठो निष्कृतिको अलसः विषादि दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनं जयं प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममेति या मन्यते तमसावृतां सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते ऋजुनं प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसे सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभम् अभ्यासाद् रमते यत्र दुःखान्तं च निगच्छति यत्तद् अग्रे विषमेव परिणामे अमृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजम्
विषयैरिन्द्रियसंयोगाद् यत्तद् अग्रे अमृतोपमं परिणाम विषमेव तत्सुखं राजसं सुतं यत्तद् अग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमुदात्थं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां च दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यद्भिः स्यात् त्रिभिः गुणैः ब्राह्मणक्षत्रियवेषां शूद्राणां च परं तपं कर्माणि प्रविभक्तानि स्वभावप्रवैर्गुणैः समोदमस्तपः शौचं क्षान्तिरार्जवम् एव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौचं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिगोरक्षवाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणामनभ्यस्तमभ्यश्च सिद्धिं विन्दन्ति मानवः श्रेयान् स्वधर्मविगुणः परधर्मासनुष्ठितात् स्वभावनियतं कर्म कुर्वम् आप्नोति किल्बिषां सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निर्वावृताम् असक्तं बुद्धि सर्वत्र जितात्मा विगतस्पृहं नैष्कर्म्यं सिद्धिं परमां संन्यासेन अधिगच्छति सिद्धिं प्राप्तो यया ब्रह्म तथाप्नोति निबोध मे ता समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषविदस्य च विविक्तस्य विलग्भासि यत वाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्न आत्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादमवाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अतः चेत्तमहंकारान् न श्रोष्यसि विनक्ष्यसि यद् अहंकारम् आश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्तां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तुं नेच्छसि यत् मोहात् करिष्यसि अवसु अपि तत् ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादां परां शान्तिं स्थानप्राप्स्यसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्याद् गुह्यतरं मया विमृश्येतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टो असि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्जाजी मां नमस्कुरु मामे वेश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य माम् एकं शरणं व्रज अहं त्वां सर्वपापेभ्यो
मुक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां यो अभ्यसूयते य इमं परमं गुह्यं मद्भक्तेषु अभिधास्यते भक्तिं मयि परां कृत्वा मामे वैश्यति असंशयः न च तस्माद् मनुष्येषु कश्चित् मे प्रियकुत्तमः भविता न च मे भूतस्माद् अन्यः प्रियतरो भुवि अध्यस्येते च य इमं धर्म्यं संवादम् आवयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धावान् अयसो यस्तं शृणुयादपि यो नरः सोऽपि मुक्तः शुभां लोकान् प्राप्नुयात् पुण्यकर्मणां कश्चित् एतत्श्रुतं पार्थ त्वयैकाग्रेण चेतसां कश्चित् ज्ञानं सम्मोहं प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिलब्धा तत्प्रसादात् मयाच्युतं स्थितोऽस्मि गतसन्देहं करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इवम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद् गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादम् इदम् अद्भुतं केशवा अर्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुर् तच्च संस्मृत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयभूतिर्ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मक्षुसंन्यासयोगो नाम अष्टादशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे। जय पतित पावन परम करुणामय परम आराध्यतम नित्यलीला प्रविष्ट विष्णुपाद परमहंस शिला भक्ति वल्लभ तीर्थ गोस्वामी गुरु महाराज की जय। जय नित्यलीला प्रविष्ट विष्णुपाद परमहंस शिला भक्ति दयित माधव गोस्वामी परम गुरु महाराज की जय। जय नित्यलीला प्रविष्ट विष्णुपाद परमहंस जगद्गुरु श्री शिला भक्ति सिद्धांत सरस्वती गोस्वामी ठाकुर प्रभुपाद की जय। जय श्री